ఓం నమ ఈ ఈరోజు సోమవారం శివయ్యకు చాలా ప్రీతికరమైన రోజు మరియు ఆరుద్ర నక్షత్రం అంటే చాలా ప్రీతి ఈ రోజున ఈ అష్టకాన్ని ఎవరైతే వింటారో చదువుతారో వారికి అష్ట కష్టాలు దూరమవుతాయి శత్రువుల నుండి రక్షణ కలుగుతుంది ए कार्यं तलपेटिना विजयं साधु हे चन्द्रचूडमदनान्त स्थाणो गिरीश गिरिजेशमहेशम्भो भूतीशभीतभयसूदन मामनाथम् संसारदुःखगहना सरक्षा, हे पार्वती पार्वतीहृदयवल्लभचन्द्रमौळे भूताधिपप्रमदनाथगिरीशचापा हे वामधेव भवरुद्रपिनाकपाणे संसारदुःखगहनाज्जयदीसरक्षा हे नीलकण्ठवृषभध्वज पञ्चवक्त्रा लोकेशशेषवलय सर्वा, हे दूर्झटे पशुपते गिरिजापते माम् संसारधुकगहनाज्जयदी सरक्षा हे विश्वनाथ शिवशङ्करदेवदेवा गङ्गाधरप्रमतनायकनन्दिकेशाणीश्वरान्धकरिपोहरलोकन संसारदुःखगहना जगदीसरक्षा वाराणसीपुरपते पुरपते मणिकर्णिकेशा वीरीशदक्षमखकालविभो गणेश सर्वज्ञ सर्वहृदयैकनिवासनाता संसारदुःखगहना जयदीश रक्षा श्रीमन्महेश्वरकृपामय हे दयालो हे व्योमकेशसिति भस्माङ्गरागनृकपालकलापमाला संसारदुःखगहनात् जयति स रक्षा कैलासशैलविनिवासवृषाकपेः मृत्युञ्जया त्रिनयनत्रिजगन्निवास नारायणप्रियमदापः शक्तिनाथ संसार दुःखगहना जगदीसरक्षा विश्वेश विश्वभवनाशकविश्वरूपा विश्वात्मकात्रिभुवनैकगुणादिकेश हे विश्वनाथ करुणामय दीनबन्धो संसारदुःखगहना जगदीशरक्षा गौरीविलासभवनाय महेश्वराय पञ्चाननाय शरणागतकल्पकाय सर्वाय सर्वजयतामधिपाय तस्मै धारित्र्यदुःखदहनाय नमः शिवाय इति श्रीमत्परमहंसपरिव्राजकाचर्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ श्रीशिवनामवल्याष्टकं सम्पूर्णम् నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి